सिरंच मे स्वाहा अग्ना विष्णुभ्यामिदन्न मम यज्ञपुरुषाय नमः अग्नये नमः उतवाय नमः उताशने नमः कृष्णवर्त्मने नमः देवमुखाय सप्तविश्वाय नमः वैश्वानराय नमः जातवेदसे नमो नमः यज्ञपुरुषाय नमः आद्योपहार नैवेद्यं समर्पयामि वैश्वानराय विद्महे लीलाय धीमहि तन्नो अग्निः प्रचोदयात् चित्तं प्रबुधावने चतो तदा धातॄणां भुवनस्य स्मृतिर्देवगं सवितारो मादिशाहो नमो यज्ञविश्वरो वा बृहस्पतिर्देवाः पान्तु यजमानं निर्धात् गुरुविचारो वैसर्वृहूतपरोक्षो सनः प्रजायै हरेशमणेन्द्रमानो रेर्जं मापरादाः येन सपत्रावधे भवन्तीन्द्राग्निभ्यामबाधा भेदान् वसवोरुद्रा आदित्या उपरिप्रजमोग्रञ्चेता यजमानमकरण्ण अग्रविड्डेशि यो गोषितनयसिद्ध्या यमन्नो यज्ञं वेदस्व अस्य कर्मो हरो मेद हरे हरे ब्रह्मणे नमो नमः उत्तिष्ठन्तो भूत विजाजा हीयते भूमि मार्गा हे तेषाम् अविरोधेन ब्रह्मकर्म द्वारभे వెనక వేసేయండి ఇంకోటి వాళ్ళ ప్రాణి भर्गो देवस्य श्रीमानृधा गोत्रोद्भवस्य दोतपल्लगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य श्यामलादेवीनामधेयस्य अखिलसायनामधेयस्य चरणीनामधेयस्य ताडपल्लगोत्रोद्भवस्य साईरामकृष्णनामधेयस्य श्राव्यानामधेयस्य प्रियानामधेयस्य रोशन्नामधेयस्य सहगुणध्वान् ध्वानं यजमान्याय ब्रह्ममा हेलो అవునన్నా ఏది పెట్టినా పర్లేదు వీళ్ళ ఫోటోనే లేదు రా అయితే చిన్న మాట అన్న రాముల వారి కోటి తరంరాల పూజ అంతే టైటిల్ హెడ్డింగ్ సరే అన్న ఓకే పెట్టిన పడుని సామాన్లు చూపించండి అక్కడ పెట్టిందంటే అలా చేస్తారా
ओम एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश ओम सप्तदे अग्ने समिधः सप्तजिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्र सप्तधात्वा यन्ति सप्तयोनिरा प्रणस्व घृतेन स्वाहा सप्तहोत्रय ओम युवं वस्त्राणि वसावसाधे युवोरच्छिद्रामन्तवो सर्गाः अवादिरमनुदान विश्वर्तेन मित्रावरुणासतेथे ओम पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ओम वसोर्धाराञ्जुहोति वसोर्मेधारा दिवा एषा हूयते घृतस्य वा एनमेषा धारा पुष्मिल्लोके पिन्वमाणोपतिष्ठत आद्येन जुहोति जो वा आद्यन्ते जो वसोर्धारा तेजसेवास्मै तेजो वृन्दे ठोकामा वै वसोर्धारा कामानेवावरुन्धे शिञ्च मे मयस्य मे प्रियञ्च मे नु कामस्य मे गौणदस्य मे भद्रञ्च मे श्रेयस्य मे वस्यस्य मे यस्य मे भगस्य मे द्रविणञ्च मे यन्ताय मे धर्ताय मे क्षेमस्य मे धृतस्य मे विश्वञ्च मे मास्य मे संविच्छ मे ज्ञात्रञ्च मे सूक्ष्म मे प्रदूष्य ओम अग्नेन यस्वथाराये अस्मान् विश्वान् देव वयुनानि विद्वान् योध्यस्मज्जुहुरान मे नो भूयिष्ठान् ते नम भुक्तिं विधेम प्रवशुक्राय भानवे भरद्वगो हव्यं मतिं चाग्नये सुपूतं यो देव्यानि मानुषा जिनो गुष्यन्तर्विश्वानि विद्मनाजिगादि अच्छागिरो मतयो देवयन्ति रग्नीयन्ति द्रविणं भिक्षमाणाः सुसंद्रहगो सुप्रतीगुस्वञ्चगो हव्यवाहमरतिं मानुषाणाम् अग्ने त्वमस्मद्योध्यमेव अनग्नित्राभ्यमन्तवृष्टेः पुनरस्मभ्यगोसु विदायते वक्षां विश्वेभिरजरेभिर्येत्रा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्य पृथ्वी बहुलान उर्वे भवातोकायतनया हिंयोः प्रकारवो मननावत्स्यमानादे वद्रीजेन्न यथदे वयन्तः दक्षिणावाड्वाजिनी प्राच्येति